श्री हनुमदष्टोत्तर शतनाम स्तोत्र ओम श्री गणेशाय नमः। अतिपाटल वक्त्राब्जं धृतहेमाद्रि विग्रहं आञ्जनेयं शंखचक्रं पाणिं चेतसि धीमहि पारिजात प्रियो योगी हनुमान्द्रि हरिप्रियः प्रवगेन्द्रः पिंगलाक्षः शीघ्रगामी दृढ़व्रतः शंखचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रम संपन्नो रामदूतो महायशः सौमित्रि जीवन करो लंका विक्षोभकारकः उदधिक्रमणः सीता शोक हेतु हरो हरिः बली राक्षस संहरता दशकंठ मदापहः बुद्धिमान्यऋतवधु कंठसूत्र विदारकः सुग्रीव सचिवो भीमो भीमसेन सहोदरः सावित्र विद्या संसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैल निवासवान् किंचुका भोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लंका निवासिनां अक्षशत्रो विनग्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखश्चुचिः विशुद्धात्मा विज्वरश्च शटावान् पाटलाधरः परतप्रेमजनकश्चि रवासामहोक्षद्रिक महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहरता च वृषपरवावृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याक्षो दुन्दुविस्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथिरानेक लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णो रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शे सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतेर्नाम पदेर्दिव्येर् यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थेऽन्तर्नमोऽन्तकैः एतेर्नामभिरव्यग्रे कृच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षोदपमृत्यवः विनश्यन्ते हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन् नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहं आञ्जनेयं शंखचक्रं पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान्द्रि हरिप्रियः प्रवगेन्द्रः पिंगलाक्षः शीघ्रगामी दृढ़व्रतः शंखचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रम संपन्नो रामदूतो महायशः सौमित्रि जीवन करो लंका विक्षोभकारकः
उदधिक्रमण सीता शोक हेतु हरो हरिः बली राक्षस संहरता दशकंठ मदापह बुद्धिमान्य ऋतवधु कंठसूत्र विदारक सुग्रीव सचिवो भीमो भीमसेन सहोदर सावित्र विद्या संसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैल निवासवान् किंचुका भोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लंका निवासिनां अक्षशत्रो विनग्नश्च रक्षो मात्यभयावहः वीरहा मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखश्चुचिः विशुद्धात्मा विज्वरश्च शटावान्पाटलाधरः परतप्रेमजनकश्चि रवासामहोक्षद्रिक महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहरता च वृषपरवावृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याक्षो दुन्दुविस्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथिरानेक लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णो रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतेर्नाम पदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थेऽन्तर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे कृच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षोदपमृत्यवः विनश्यन्ति हनुमस्ते नाम सङ्कीर्तनक्षणे भगवन् हनुमन् नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहं आञ्जनेयं शङ्खचक्रं पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान्द्रिहरिप्रियः प्रवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढभृतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रम सम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लंका विक्षोभकारकः उदधिक्रमणः सीता शोक हेतु हरो हरिः बली राक्षस संहरता दशकंठ मदापह बुद्धिमान्य ऋतवधु कंठसूत्र विदारक सुग्रीव सचिवो भीमो भीमसेन सहोदर सावित्र विद्या संसेवी चरितार्थो महोदय वासवाभीष्टदो भव्यो हेमशैल निवासवान् किंचुका भोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लंका निवासिनां
अक्षशत्रु विनग्नश्च रक्षोमात्य भयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामः प्रदः प्रांशुमुखश्चुचिः विशुद्धात्मा विज्वरश्च शटावान्पाटलाधरः परतप्रेमजनकश्चि रवासामहोक्षद्रिकं महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहरता च वृषपरवावृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याक्षो दुन्दुविस्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथिरानेक लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णो रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतैर्नाम पदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थेऽन्तर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे कृच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षोदपमृत्यवः विनश्यन्ति हनुमस्ते नाम सङ्कीर्तनक्षणे भगवन् हनुमन् नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहं आञ्जनेयं शङ्खचक्रं पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान्द्रिहरिप्रियः प्रवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढभृतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहरता दशकण्ठमदापहः बुद्धिमान्यऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किञ्चुकाभोग्रयतनु ऋजुरो मा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्तालङ्का निवासिनाम् अक्षशत्रो विनग्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखश्चुचिः विशुद्धात्मा विज्वरश्च शटावान्पाटलाधरः परतप्रेमजनकश्चि रवासामहोक्षद्रिकं महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहरता च वृषपरवावृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः
सर्वभूतादिगो मनो रौद्राकृतिर भीम कर्मा भीमाक्षो भीम दर्शन सुदर्शन करो व्यक्तो व्यक्ताक्षो दुंदु विश्वन सुवेलचारी मेनाक हर्षदो हर्षण प्रिय सुलभ सुव्रतो योगी योगी सेव्यो भयापह वालाग्निमथिरानेक लंकावासी गृहोच्चय वर्धनो वर्धमानश्च रोचिष्णो रोमशो महान महादष्ट्रो महाशूर सद्गति सत्परायण सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान मौंजी कृष्णा जिनधरो मंत्रज्ञो मंत्रसारथि जितारातिहि षडुर्मिश्च सर्वप्रिय हितेरतः एतेर्नाम पदेर दिव्येर यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद् भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थेऽन्तर्नमोऽन्तके एतेर्नामभिरव्यग्रे कृच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षोदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन् नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञाति प्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहं आञ्जनेयं शंखचक्रं पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान्द्रिहरिप्रियः प्रवगेन्द्रः पिंगलाक्षः शीघ्रगामी दृढ़व्रतः शंखचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रम संपन्नो रामदूतो महायशः सौमित्रजीवन करो लंका विक्षोभकारकः उदधिक्रमणः सीता शोकहेतु हरो हरिः बलीराक्षस संहरता दशकंठ मदापहः बुद्धिमान्यऋतवधु कंठसूत्र विदारकः सुग्रीव सचिवो भीमो भीमसेन सहोदरः सावित्र विद्या संसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैल निवासवान् किंचुकाभोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लंका निवासिनां अक्षशत्रो विनग्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखश्चुचिः विशुद्धात्मा विज्वरश्च शटावान्पाटलाधरः परतप्रेमजनकश्चि रवासामहोक्षद्रिक महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहरता च वृषपरवावृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शन करो व्यक्तो व्यक्ताक्षो दुन्दुविश्वनः सुवेलचारी मेनाक हर्षदो हर्षण प्रिय सुलभ सुव्रतो योगी योगी सेव्यो भयापह वालाग्निमथिरानेक लंकावासी गृहोच्चय वर्धनो वर्धमानश्च रोचिष्णो रोमशो महान महादष्ट्रो महाशूर सद्गति सत्परायण सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान
मौंजी कृष्णा जिन धरो मंत्रज्ञो मंत्र सारथि जितारातिहि षडुर्मिश्च सर्व प्रिय हिते रतः एतेर्नाम पदेर दिव्येर यह स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद् भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थेऽन्तर नमोऽन्तके एतेर्नामभिरव्यग्रे कृच्यते हनुमान् भवान् ऋणरोगादि दारिद्र्य पापक्षोदपमृत्यवः विनश्यन्ते हनुमस्ते नाम संकीर्तन क्षणे भगवन हनुमन नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञाति प्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रह आञ्जनेयं शंखचक्र पाणिं चेतसि धीमहि पारिजात प्रियो योगी हनुमान्द्रिहरिप्रियः प्रवगेन्द्रः पिंगलाक्षः शीघ्रगामी दृढ़व्रतः शंखचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रम संपन्नो रामदूतो महायशाः सौमित्रजीवन करो लंका विक्षोभकारकः उदधिक्रमणः सीता शोकहेतु हरो हरिः बलीराक्षस संहरता दशकंठ मदापहः बुद्धिमान्यऋतवधु कंठसूत्र विदारकः सुग्रीव सचिवो भीमो भीमसेन सहोदरः सावित्र विद्या संसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैल निवासवान् किंचुकाभोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लंका निवासिनां अक्षशत्रो विनग्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखश्चुचिः विशुद्धात्मा विज्वरश्च शटावान्पाटलाधरः भरतप्रेमजनकश्चि रवासामहोक्षद्रिक महास्त्रबंधन सहो ब्रह्मचारी यतीश्वरः महौषधोपहरता च वृषपरवा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरो नन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याक्षो दुन्दुविस्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथिरानेक लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णो रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शे सौम्यवेशो हेमयज्ञोपवीतिमान् मौंजी कृष्णा जिन धरो मंत्रज्ञो मंत्र सारथिः जितारातिः षडुर्मिश्च सर्व प्रिय हिते रतः एतेर्नाम पदेर दिव्येर यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद् भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थेऽन्तर नमोऽन्तके एतेर्नामभिरव्यग्रे कृच्यते हनुमान् भवान् ऋणरोगादि दारिद्र्य पापक्षोदपमृत्यवः विनश्यन्ते हनुमस्ते नाम संकीर्तन क्षणे भगवन् हनुमन नित्यं
राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञाति प्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहं आञ्जनेयं शङ्खचक्रं पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान्द्रिहरिप्रियः प्रवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहरता दशकण्ठमदापहः बुद्धिमान्यऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किञ्चुकाभोग्रयतनु ऋजुरो मा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लङ्का निवासिनाम् अक्षशत्रो विनग्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखश्चुचिः विशुद्धात्मा विज्वरश्च शटावान्पाटलाधरः भरतप्रेमजनकश्चि रवासामहोक्षद्रिक महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहरता च वृषपरवावृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याक्षो दुन्दुविस्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथिरानेक लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णो रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतैर्नाम पदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थेऽन्तर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे कृच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षोदपमृत्यवः विनश्यन्ति हनुमस्ते नाम सङ्कीर्तनक्षणे भगवन् हनुमन् नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञाति प्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहं आञ्जनेयं शङ्खचक्रं पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान्द्रिहरिप्रियः प्रवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः
स्थायी विक्रम संपन्नो रामदूतो महायशः सौमित्री जीवन करो लंका विक्षोभकारकः उदधिक्रमणः सीता शोक हेतु हरो हरिः बली राक्षस संहरता दशकंठ मदापह बुद्धिमान्य ऋतवधू कंठसूत्र विदारकः सुग्रीव सचिवो भीमो भीमसेन सहोदरः सावित्र विद्या संसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैल निवासवान् किंचुका भोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लंका निवासिनां अक्षशत्रो विनग्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखश्चुचिः विशुद्धात्मा विज्वरश्च शटावान्पाटलाधरः भरतप्रेमजनकश्चि रवासामहोक्षद्रिकं महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहरता च वृषपर्वावृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगोमनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याक्षो दुन्दुविस्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथिरानेक लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णो रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतैर्नाम पदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थेऽन्तर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे कृच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षोदपमृत्यवः विनश्यन्ति हनुमस्ते नाम सङ्कीर्तनक्षणे भगवन् हनुमन् नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहं आञ्जनेयं शङ्खचक्रं पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान्द्रिहरिप्रियः प्रवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढभृतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रम सम्पन्नो रामदूतो महायशः सौमित्रिजीवनकरो लंका विक्षोभकारकः उदधिक्रमणः सीता शोक हेतु हरो हरिः बली राक्षस संहरता दशकंठ मदापह बुद्धिमान्य ऋतवधू कंठसूत्र विदारकः सुग्रीव सचिवो भीमो भीमसेन सहोदरः सावित्र विद्या संसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैल निवासवान् किंचुका भोग्रयतनु ऋजुरोमा महामतिः
महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भ निर्भेत्ता भेत्तालंका निवासिनां अक्षशत्रो विनग्नश्च रक्षो मात्य भयावहः वीरहा मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामं प्रदः प्रांशुमुखश्चुचिः विशुद्धात्मा विज्वरश्च शटावान्पाटलाधरः भरतप्रेमजनकश्चि रवासामहोक्षद्रिकं महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहरता च वृषपरवावृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याक्षो दुन्दुविस्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथिरानेक लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णो रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शे सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतैर्नाम पदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थेऽन्तर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे कृच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षोदपमृत्यवः विनश्यन्ति हनुमस्ते नाम सङ्कीर्तनक्षणे भगवन् हनुमन् नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहं आञ्जनेयं शङ्खचक्रं पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान्द्रिहरिप्रियः प्रवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढभृतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहरता दशकण्ठमदापहः बुद्धिमान्यऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किञ्चुकाभोग्रयतनु ऋजुरो मा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्तालङ्का निवासिनां अक्षशत्रो विनग्नश्च रक्षो मात्य भयावहः वीरहा मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामं प्रदः प्रांशुमुखश्चुचिः विशुद्धात्मा विज्वरश्च शटावान्पाटलाधरः भरतप्रेमजनकश्चि रवासामहोक्षद्रिकं महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहरता च वृषपरवावृषोदरः
सूर्यो पलालितः स्वामी पारिजाता वतंसकः सर्व प्राणधरो नन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शन करो व्यक्तो व्यक्ताक्षो दुन्दुविस्वनः सुवेलचारी मेनाक हर्षदो हर्षण प्रियः सुलभः सुव्रतो योगी योगी सेव्यो भयापहः वालाग्निमथिरानेक लंकावासि गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णो रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतेर्नाम पदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थेऽन्तर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे कृच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षोदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन् नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञाति प्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहं आञ्जनेयं शङ्खचक्रं पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान्द्रिहरिप्रियः प्रवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढभृतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहरता दशकण्ठमदापहः बुद्धिमान्यऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किञ्चुकाभोग्रयतनु ऋजुरो मा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्तालङ्का निवासिनाम् अक्षशत्रो विनघ्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखश्चुचिः विशुद्धात्मा विज्वरश्च शटावान्पाटलाधरः भरतप्रेमजनकश्चि रवासामहोक्षद्रिक महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहरता च वृषपरवावृषोदरः सूर्योपलालितः स्वामी पारिजाता वतंसकः सर्वप्राणधरो नन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शन करो व्यक्तो व्यक्ताक्षो दुन्दुविस्वनः सुवेलचारी मेनाक हर्षदो हर्षण प्रियः सुलभः सुव्रतो योगी योगी सेव्यो भयापहः वालाग्निमथिरानेक लङ्कावासि गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णो रोमशो महान् महादष्ट्रो महाशूरः
सदगति सतपरायण सौम्यदर्शी सौम्यवेशो हेम यज्ञोपवीतिमान मौंजी कृष्णा जिनधरो मंत्रज्ञो मंत्रसारथि जितारातिहि षडुर्मिश्च सर्व प्रिय हिते रतः एतेर्नाम पदेर दिव्येर यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद् भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थेऽन्तर्नमोऽन्तके एतेर्नामभिरव्यग्रे कृच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षोदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन् नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञाति प्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहं आञ्जनेयं शङ्खचक्रं पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान्द्रिहरिप्रियः प्रवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहरता दशकण्ठमदापहः बुद्धिमान्यऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किञ्चुकाभोग्रयतनु ऋजुरो मा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लंका निवासिनां अक्षशत्रो विनघ्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखश्चुचिः विशुद्धात्मा विज्वरश्च शटावान्पाटलाधरः परतप्रेमजनकश्चिरवासामहोक्षद्रिकं महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहरता च वृषपरवावृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याक्षो दुन्दुविस्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथिरानेक लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णो रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौंजी कृष्णा जिनधरो मंत्रज्ञो मंत्रसारथिः जितारातिः षडुर्मिश्च सर्व प्रिय हिते रतः एतेर्नाम पदेर दिव्येर यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद् भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थेऽन्तर्नमोऽन्तके एतेर्नामभिरव्यग्रे कृच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षोदपमृत्यवः
विनश्यन्ति हनुमस्ते नाम संकीर्तन क्षणे भगवन हनुमन नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञाति प्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते।